puzzle of daily lives, let's take a moment in practicing deep breathings of yoga. Inhale positivity and exhale stress. The essence of yoga lies in its simple breathing. So without further ado, let's dive into the spirit of yoga, and may I welcome the students from grade 2 to grade 5 for a wonderful and a mesmerizing yoga display. I'll go for skit. यत्र यत्र स्थितो देव
धातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं त्वमेका भवानी गवाब्दावपारे महादुःखभीरु पपात प्रकामे प्रलोभे प्रमत्त कुसंसारपाश प्रबद्धस्य नाहम् गतिस्त्वं त्वमेका भवानी गतिस्त्वं त्वमेका भवानी ध्यानयोगं न जानामि तन्त्रं न च स्तोत्रमन्त्रं न जानामि पूजां न च न्यासयोगम् गतिस्त्वं त्वमेका भवानी न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि माता गतिस्त्वं त्वमेका भवानी।